पुरुषयोगे क्षरश्चाक्षर एव क्षर सर्वाणि भूतानि गूढस्थोऽक्षर उच्यते उत्तमपुरुषस्तन्यां परमात्मेत्युदाहृतां यो लोकत्रयमाविश्य विभक्तव्य ईश्वरा यस्माक्षरमधीतोऽहम् अक्षरादमिदोत्तमाम् अतोऽस्मि लोके वेदे च प्रतिदिनं पुरुषोत्तमाम् यो मामेव सम्मूढो ज्ञानादिपुरुषोत्तमं स सर्वविभजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुख्यं मया नः एतद्बुद्धा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सत् इति सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मां शुचाम् ॐ तत्सत् श्रीमद्भगवद्गीतासु